श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। अस्तु गुरुजी, अधुना कुर्वन्तु। तर्हि कुतः प्रारभ्यते? कुतः आरभ्यम्? इदं तु बोध्यम् इति अस्ति। तत्र भवद्भिः किमपि अभेदान्वय घटो घट इत्यस्य विषये प्रोक्तमासीत्। तर्हि तत्र आगामिनी कक्षायाम् आगामिन्यां कक्षायाम् अस्तु। तर्हि इदं तु बोध्यं विशेषण विभक्ते प्रभेदार्थकत्वे घटो न नीलः इत्यादो नया नीलादि अभेदा भाव एव प्रत्यायिष्यते न तु नीलादि भेदः। यादृश समविव्याहारस्थले येन संबंधेन यत्र धर्मिणि येन रूपेण यदवत्वं नय सत्त्वे प्रतीयते तादृशस्थले नया तद्धर्मिणि तादृश संबंधावच्छिन्न तादृश धर्मावच्छिन्न प्रतियोगिताक तदभावबोधस्य सिद्धत्वात् प्रतियोग्य भावान्वयो च इत्यादेरपि अयमेव अर्थः। एवंच नयो भेदबोधकत्वं न कुत्रापि संभवति। अनीलं घटमान इत्यादो घटसामानाधिकरण्यानुरोधेन नीलपरस्य नीलभिन्नपरतया नयो भेदवत्येव लक्षणायाः उपगन्तव्यत्वात्। इदानीं गदाधरः एवं ब्रवीति यत् अनया रीत्या अभेदस्य संसर्गमर्यादयापि भानं भवितुमर्हति अथ च अभेदस्य प्रकारतयापि भानं भवितुमर्हति। तत्र काचित् महती समस्या नास्ति। परन्तु तथा सत्यपि अनुभव विषये किञ्चित् वक्तव्यम्। एवं प्रवादः विद्यते यत् नयः भेदबोधकत्वं। तर्हि नयः भेदबोधकत्वं यदा उच्यते स प्रवादः खंडितः भवेत्। सा स्वीकृतिः समुचिता न स्यात्। कुतो न स्यात्? यदि विशेषण विभक्तेरभेदार्थकत्वं स्वीक्रियते तर्हि नयः भेदवाचकत्वं नैव भवितुमर्हति। कुतो न भवितुमर्हति? तत्र कारणमिदम्। एकः नियमः प्रतिपादितः। प्रतियोग्यभावान्वयौ तुल्ययोगक्षेमौ। कः अभिप्रायः अस्य नियमस्य अयम् अभिप्रायः यत् यादृश समविव्याहारस्थले येन संबंधेन यत्र धर्मिणि येन रूपेण यद्वत्वं नय असत्त्वे प्रतीयते तादृशस्थले नया तद्धर्मिणि तादृश संबंधावच्छिन्न तादृश धर्मावच्छिन्न प्रतियोगिताक तदभाव बोधः व्युत्पत्ति सिद्धः।
अयमेव तावत् प्रतियोग्य भावान्वयौ तुल्ययोगक्षेमौ इति नियमस्य अर्थः भवति। तथा च पश्यतु, यदि भूतले घटः इति कथनेन भूतले संयोग संबंधेन घटः प्रतीयते, तर्हि भूतले न घटः इति कथनेन संयोग संबंधावच्छिन्न घटत्वावच्छिन्न प्रतियोगिताकः अभावः भूतले प्रतीयते। तथैव अत्र नीलो घटः इति कथनेन यदि घटे नीला भेदः प्रतीयते, तर्हि घटो न नीलः इति कथनेन किं प्रतीयताम्? तर्हि तत्र येन संबंधेन नीला भेदः घटे प्रतीयते, तत्संबंधावच्छिन्न नीला भेदत्वावच्छिन्न प्रतियोगिताकः अभावः घटे बोधनीयः। तत्संबंधावच्छिन्न प्रतियोगिताक नीला भेदत्वावच्छिन्न प्रतियोगिताको अभावः घटे बोधनीयः इति अवगन्तव्यम्। परन्तु अनया रीत्या यदि घटे नीला भेदाभावः प्रतीयते, तर्हि कुत्रचिदपि भेदस्य प्रतीतिः न भवति नया। यतो हि अत्र नया किं प्रतीयते? अत्यन्ताभावः। नया तावद् अत्यन्ताभावः प्रतीयते। परन्तु नयः भेदबोधकत्वं व्युत्पत्ति सिद्धं शास्त्रेषु प्रसिद्धं कोशादिषु प्रसिद्धं विद्यते। तथा च लौकिकाः अपि एवमेव व्यवहरन्ति। यत् नयः भेदबोधकत्वं भवति तदिदम् असमञ्जसं भवति। तदेवाह विशेषण विभक्तेरभेदार्थकत्वे घटो न नीलः इत्यादौ नया नीलादि अभेद अभाव एव प्रत्यायिष्यते। नीला भेदस्य अभावः एव नया बोधयिष्यते, न तु नीलादि भेदः। कुतः? तत्र कारणं प्रतिपादितं। यादृश समव्यवहार स्थले येन संबंधेन यत्र धर्मिणी येन स्वरूपेण यदवत्वं प्रतीयते यद नयसत्वे प्रतीयते, तादृश स्थले नया ताद्धर्मिणी तादृश संबंधावच्छिन्न तादृश धर्मावच्छिन्न प्रतियोगिताक तदभावबोधस्य व्युत्पत्ति सिद्धत्वात् प्रतियोग्य भावान्वयौ च तुल्य योगक्षेमौ इति नियमस्य अयमेव अभिप्रायः भवति। तथा च किमायातं नयः भेदबोधकत्वं कुत्रचिदपि न संभवति। पुनः किं वदति ग्रन्थकारः? अनीलं घटमानय इत्यादौ घटपद सामानाधिकरण्यानुरोधेन कश्चन यदि ब्रवीति चेत् अस्तु मास्तु अत्र नयः भेदबोधकत्वं, परन्तु समस्त स्थले नयः भेदबोधकत्वं भविष्यति। अनेलं घटमानय इत्यादौ नयः भेदबोधकत्वं भविष्यति। यतो हि तत्र घटभेदवतः बोधो भवति। तर्हि भेदवाचकत्वं नयः आवश्यकमस्ति इति यदि कश्चन ब्रवीति चेत् तर्हि तं प्रति ग्रन्थकारः एवमाह यत् अनीलं घटमानय इत्यादौ घटपद सामानाधिकरण्यानुरोधेन अनीलं घटमानय इति यदा प्रयुज्यते तत्र घटपद सामानाधिकरण्यानुरोधेन घटपदस्य सामानाधिकरणं विद्यते। तस्य सामानाधिकरणस्य अनुरोधेन अनीलपदस्य नीलभिन्नपरतया अनीलपदं नीलभिन्नपरकं, तर्हि अनीलपदं नीलभिन्नपरमस्ति। अतएव नयः भेदवत्येव लक्षणायाः उपगन्तव्यत्वात् नयः भेदवती एव लक्षणा स्वीकर्तव्या। नयः भेदवत्येव लक्षणा स्वीकर्तव्या, भेदवत्येव लक्षणायाः उपगन्तव्यत्वात्। तर्हि किं कः बोधः भवति? नीलभेदवद् घटस्य बोधः भवति, नीलभेदवतः घटस्य बोधो भवति। तर्हि अनीलपदेन नीलभेदवतः बोधः अपेक्षितः। तर्हि नयः तत्रापि भेदबोधकत्वं न भविष्यति, अपितु भेदवद्बोधकत्वं भविष्यति। भेदवद्बोधकत्वं भविष्यति। तथा च
तत्रापि भेदवती लक्षणा स्वीकर्तव्या भवति तर्हि तत्र का समस्या भेदवत्येव लक्षणाया स्वीकर्तव्यत्वात् तत्र समस्या का समस्या एषा अस्ति यदि मुख्य प्रयोगः कुत्रचित् अस्ति चेत् तदानीमेव लक्षणा स्वीक्रियते अत्र तु भवदुक्तरीत्या भेदे मुख्य प्रयोगः नैव अन्वेषयितुं शक्यः परन्तु लाक्षणिकः प्रयोगस्तु विद्यते इति एतदपि अत्र असामञ्जस्य बीजमस्ति चिन्ता बीजमस्ति तदेवाह यत् अनिलं घटमान इत्यादौ घटपदसामानाधिकरण्यानुरोधेन यतो हि घटपदसामानाधिकरण्यं तत्र बोधनीयं तर्हि घटपदसामानाधिकरण्यं तु भेदस्य न भवितुमर्हति भेदात् घटः अभिन्नः नास्ति समानाधिकरणौ समानाधिकरणे ये पदे भवतः तयोरर्थयोः अभेदान्वयबोधः भवति तर्हि तयोरर्थयोः अभेदान्वयबोधः भवति इति रीत्या तत्र अनिलं घटमाने इत्यत्र भेदवती एव लक्षणायाः स्वीकर्तव्यत्वम् तदेवाह अनया रीत्या नयपदस्य कुत्रचिदपि भेदबोधकत्वं न भविष्यति इदं तु तत्त्वम् असमस्तनीलो घट इत्यादि स्थले अभेदस्य संसर्गतोपगमेपि गौरव विरहात् गुरुजी अत्र किन्तु अस्य दोषस्य समाधानं न दत्तं यत् मुख्य अर्थे प्रयोगः नास्ति चेत् लक्षणं कथं सः अर्थस्य समाधानं तु न दत्तं तत्र एवम् अवगन्तुं शक्यं काचित् रूढा लक्षणा भवति निरूढलक्षणा तर्हि निरूढलक्षणात्वं स्वीकर्तव्यं भविष्यति यथा कुशलपदं भवति कुशलपदस्य मुख्यः अर्थः कुशान् लाति इति कुशलः परन्तु इदानीं कुशलपदस्य सोऽयं मुख्योऽर्थः सर्वथापि विलुप्तः न कश्चिदपि तस्मिन् अर्थे कुशलपदं प्रयुङ्क्ते कुशलपदस्य प्रवीणरूपः अर्थः एव इदानीम् अवगतः भवति अवगतं तया रीत्या अवगन्तव्यम् इदं तु तत्त्वं तत्र निष्कर्षतः ब्रवीति किं कः सारः अत्र अस्मिन् विचारे तत् प्रतिपादयति असमस्तनीलो घट इत्यादि स्थले अभेदस्य संसर्गतोपगमेपि गौरवविरहात् तत्र विशेषण विभक्तेर्वृत्तिकल्पनम् अनुचितम् उच्यते भोः असमस्तनीलो घट इत्यादि स्थले यदि अभेदस्य संसर्गता स्वीक्रियते संसर्गमर्यादया भानं स्वीक्रियते तर्हि तत्र गौरवं नास्ति गौरवं नास्ति वस्तुतः तत्र लाघवमेव विद्यते तत्र लाघवमेव विद्यते यतोहि नीलो घटः इत्यत्र नीलपदस्य अर्थः भवति नीलरूपः अर्थः नीलरूपवान् घटपदस्य अर्थः भवति घटः घटत्वविशिष्टो घटः द्वयोर्मध्ये अभेदः संसर्गमर्यादया भासते इति लाघवं यतोहि अल्पानां पदार्थानाम् उपस्थितिः अपेक्षिता भवति शाब्दबोधार्थं पुनश्च शाब्दबोधे अल्पानां संसर्गाणां बोधः भवति संसर्गमर्यादया यदि तु अभेदस्य प्रकारतया भानं स्वीक्रियते तर्हि एषा स्थितिर्भवति नीलपदार्थः भेदपदार्थः अभावपदार्थः घटपदार्थः तर्हि अनेकेषां पदार्थानाम् उपस्थितिः अधिकानां पदार्थानाम् उपस्थितिरपेक्षिता पुनश्च अधिकानां संसर्गाणां बोधोऽपि अपेक्षितः तर्हि एतद्द्वयमपि गौरवं विद्यते प्रकारतावादी नये परन्तु प्रकारतावादी मते इमं गौरवं वीक्ष्य गदाधरः एवं ब्रवीति यत् वस्तुतः अस्मिन् मते
अस्मिन् मते गौरवं नास्ति। कस्मिन् मते? संसर्गतावादी मते। संसर्गतावादी मते वस्तुतः लाघवमेव विद्यते। अतएव असमस्त नीलो घटा इत्यादि स्थले अभेदस्य संसर्गतोपगमेपि गौरव विरहात् गौरवं नास्ति इति हेतोः तत्र कुतस्तावत् किमर्थं तावत् विशेषण विभक्तेः वृत्तिकल्पनम्। यदि विशेषण विभक्तेः शक्तिर्न स्वीक्रियते चेत् अर्थात् विशेषण विभक्तेः निरर्थकता भवति। विशेषण विभक्तिस्तु केवलं पदसाधुत्वार्थमेव प्रयुक्ता भवति। तर्हि विशेषण विभक्तेर्निरर्थकता वृत्तिकल्पनम् अनुचितं नाम विशेषण विभक्तेर्निरर्थकत्वं स्वीकर्तव्यं भविष्यति। तदेव वदति गदाधरः वृत्तिकल्पनम् अनुचितं यतो हि तत्र एतदपि अधिकं भवति गौरवं भवति। यतो हि सर्वास्वपि विभक्तिषु विशेषण विभक्तिषु अभेद रूपार्थ कल्पनं कर्तव्यं भवति। अभेद रूपे अर्थे विभक्तीनां विधानं कुत्रचिदपि नास्ति। पाणिनेः किमपि तादृशं सूत्रं नास्ति यद् विशेषण विभक्तेः कञ्चित् अर्थं विदधाति। अतएव तदेवाः विशेषण विभक्तेर्वृत्तिकल्पनम् अनुचितम्। तथा च किं स्वीकर्तव्यं? सारांशतः निष्कर्षतः अत्र एवं प्रोक्तं यद् वस्तुतः अभेदस्य संसर्गमर्यादया भानमेव उचितम्। अभेदस्य संसर्गमर्यादया भानमेव उचितम्। तदेव इदानीं वदति ग्रन्थकारः। न च यत्र अभेदे विशेषण विभक्ते शक्तिभ्रमः स्वारसिकलक्षणाग्रहो वा तत्र सर्वमत एव अभेद प्रकारकस्य बोधस्य नीलो घटः इत्यादि वाक्यादुत्पत्त्या तादृश समविव्याहार ज्ञानस्य द्वितीय बोधे हेतुताद्वयं कल्पनीयम् अभेदस्य संसर्गवादिना इति गौरवम्। कश्चन एवं पूर्वपक्षं समुपस्थापयति। सः वदति भवता एवं प्रोक्तमस्ति यत् अभेदस्य संसर्गतावादिमते गौरवं नास्ति लाघवम् अस्ति। अथ च अभेदस्य प्रकारतावादिमते गौरवम् अस्ति। परन्तु निपुणं निभालितं चेत् तर्हि संसर्गतावादिमते गौरवमस्ति, प्रकारतावादिमते एव लाघवम्। कुतः? तत्र एवं वदति यत्र अभेदे विशेषण विभक्ते शक्तिभ्रमः स्वारसिकलक्षणाग्रहो वा तत्र सर्वमत एव अभेद प्रकारकबोधस्य नीलो घट इत्यादि वाक्यादुत्पत्त्या। पश्यतु, नीलो घटः इत्यत्र यदि कस्यचिन् मते विशेषण विभक्तेः अभेदे शक्तिभ्रमः संजातः, किं वा स्वारसिकलक्षणाग्रहो वा संजातः, स्वारसिकलक्षणाग्रहः संजातः, तर्हि इदानीं नीलपदोत्तरं या विशेषण विभक्तिः तस्याः विशेषण विभक्तेरर्थः अभेदः आगतः। सोऽयं विशेषण विभक्तेरर्थः अभेदः, सोऽयं विशेषण विभक्तेरर्थः अभेदः यः अस्ति सः विशेषण विभक्तेरर्थः अभेदः तस्य अभेदस्य प्रकारकैव भानं भविष्यति। कुतः? विभक्त्यर्थत्वात्। योऽयं विभक्त्यर्थः भवति सः तु प्रकार अर्थात् योऽयं पदार्थः भवति सः पदार्थः किं वा प्रकारतया भासते किं वा विशेष्यतया भासते। पदार्थस्य संसर्गतया भानं न भवति। अवगतम्? तर्हि पदार्थ अतएव कारक विभक्तीनां निरर्थकत्वं नैव स्वीक्रियते, विशेषण विभक्तेरेव निरर्थकत्वं स्वीक्रियते। कारक विभक्तीनां तु सार्थकत्वं स्वीक्रियते। कुतः?
यतो हि तत्र तु कारक विभक्तीनां तस्मिन् तस्मिन् अर्थे शक्तिं बोधयितुं व्याकरणादिकं विद्यते। यथा व्याकरणं भवति अपादाने पंचमी, चतुर्थी संप्रदाने, कर्मणि द्वितीया, तर्हि व्याकरणमपि शक्तिग्राहकं भवति। शक्तिग्रहं व्याकरणोपमान इति प्रोक्तमस्ति। तर्हि व्याकरणं शक्तिग्राहकं भवति। यत्र व्याकरणादिना शक्तिग्रहः तत्र शक्तिर्नास्ति, तस्य अर्थस्य संसर्गमर्यादया भानं भवति इति स्वीकृतिस्तु समुचिता नास्ति। एषा स्वीकृतिस्तु सर्वथापि अनुचिता। अतएव अत्र गदाधरः ब्रवीति यत् तत्र तु विशेषण विभक्तीनां सार्थकत्वं स्वीकर्तव्यमेव। अथ च यदि कुत्रचित् कस्यचित् शक्तिभ्रमः संजातः, किं वा स्वारसिकलक्षणाग्रहः संजातः, तर्हि तन्मते तत्र नीलो घटः इति वाक्यात् नीलाभेद प्रकारकः एव शाब्दबोधः स्वीकरणीयः भविष्यति सर्वैरपि। अर्थात सामान्यतः नीलो घट इत्यत्र अभेद संसर्गक शाब्दबोधं या स्वीकरोति तन्मतेपि यस्तावत् नीलो घट इत्यत्र सामान्यतः अपि अभेद प्रकारक शाब्दबोधं स्वीकरोति तन्मतेपि। तर्हि यन्मते अभेदे शक्तिभ्रमः स्वारसिक लक्षणाग्रहो वा भवति यदा, तत्र अभेद प्रकारतावादि मते सर्वत्रापि वस्तुतः अभेद प्रकारकः एव शाब्दबोधः स्वीकरणीयः। अभेद संसर्गतावादि मते तु कुत्रचित् नाम शक्तिभ्रमासत्वे स्वारसिक लक्षणाग्रहासत्वे अभेद संसर्गक शाब्दबोधः स्वीकर्तव्यः। स्वारसिक लक्षणाग्रह सत्वे किं वा शक्तिभ्रम सत्वे अभेद प्रकारकः शाब्दबोधः स्वीकर्तव्यः। तर्हि तन्मते शाब्दबुद्धिं प्रति द्विविधः कार्यकारणभावः अङ्गीकर्तव्यः। यदि तावत् द्विविधः कार्यकारणभावः अङ्गीक्रियते सति चैवं महती समस्या समुपस्थिता भवति। यदि द्विविधः कार्यकारणभावः अङ्गीक्रियते चेत् तर्हि गौरवं भविष्यति। यतो हि संसर्गतावादिमते द्विविध कार्यकारणभावः अङ्गीकर्तव्यः, प्रकारतावादिमते तु सर्वत्रापि एकविध एव कार्यकारणभावः अङ्गीकृतः, तर्हि तन्मते लाघवम्। तदेव उच्यते न च यत्र अभेदे विशेषण विभक्ते शक्तिभ्रमः स्वारसिक लक्षणाग्रहो वा तत्र सर्वमत एव अभेद प्रकारक बोधस्य नीलो घट इत्यादि वाक्यादुत्पत्त्या तादृश संविव्याहार ज्ञानस्य द्विविध बोधे हेतुताद्वयं कल्पनीयम् अभेदस्य संसर्गवादिना इति गौरवम्। इति गौरवमेव आपन्नं भवति। एवं तादृश समव्यवहार ज्ञान घटित सामग्र्या भिन्न योग्यता ज्ञान घटितत्वेन द्वैविध्यम् इति भिन्न विषयक प्रत्यक्षादिकं प्रति तादृश शाब्द सामग्री प्रतिबंधकताया अपि आधिक्यम्। अथ च एतदपि अवगन्तव्यम्। नैयायिकाः एवं वदन्ति समान विषयिणी शाब्दबोध सामग्री समान विषयिणी शाब्दबोध सामग्रीं प्रति तत्र यदि एकस्मिन् स्थले समान विषयक शाब्दबोध सामग्री अपि विद्यते, समान विषयक प्रत्यक्ष सामग्री अपि विद्यते, तर्हि तत्र समान विषयक प्रत्यक्ष सामग्री बलवती भवति।
तत्र तस्यां परिस्थितौ प्रत्यक्षमेव उत्पन्नं भवति, न तु शाब्दबोधः। परन्तु भिन्नविषयिणी शाब्दबोध सामग्री विद्यते चेत् तर्हि सा भिन्नविषयिणी शाब्दबोध सामग्री भिन्नविषयक प्रत्यक्षं प्रतिबध्नाति। तर्हि किम् आगतम्? भवद्भिः द्विविधः शाब्दबोधः एकस्माद् एव वाक्यात् एकानुपूर्वीक वाक्यात् द्विविधः शाब्दबोधः स्वीकृतः। तथा च एतादृश द्विविध शाब्दबोध प्रयोजिका सामग्री अपि द्विविधा भविष्यति। यतो हि शाब्दबोधः यथा भवति तदनुसारमेव योग्यता ज्ञानम् अपेक्षितं भवति। तर्हि भिन्नाकारक योग्यता ज्ञान घटिततया अभेद संसर्गक शाब्दबोध सामग्री अभेद प्रकारक शाब्दबोध संसर्ग सामग्रीतः सुतरां भिन्ना स्वीकर्तव्या। अवगतम्? तर्हि अनया रीत्या यदि समान विषयक प्रत्यक्ष सामग्री समान विषयक प्रत्यक्षं प्रति समान विषयक प्रत्यक्ष सामग्री यथा भिन्न विषयक शाब्दबोधं प्रतिबध्नाति तथैव भिन्न विषयक शाब्दबोध सामग्री अपि भिन्न विषयक तर्हि तत्र किमागतं यद् भिन्न विषयिणी प्रत्यक्ष सामग्री यदि उपस्थिता अस्ति तर्हि तत्र भिन्न विषयक प्रत्यक्षं न भवति, अपितु भिन्न विषयक शाब्दबोध एव जायते। अतएव भिन्न विषयक प्रत्यक्षं प्रति भिन्न विषयिण्याः शाब्दबोध सामग्र्याः प्रतिबन्धकत्वं। तर्हि संसर्गतावादि मते प्रत्यक्षं प्रति द्विविधा प्रतिबद्ध प्रतिबंधक भावः कल्पनीयः। यतो हि द्विविधा शाब्दबोधः स्वीक्रियते। द्विविध शाब्दबोध स्वीकारात् शाब्दबोध सामग्री अपि द्विविध सामग्री द्विविध योग्यता ज्ञानादि घटिता भवति। कदाचित् संसर्गक योग्यता ज्ञान घटिता भवति, कदाचित् अभेद प्रकारक योग्यता ज्ञान घटिता भवति। तर्हि द्वयोरपि सामग्र्योः प्रतिबन्धकत्वं स्वीकर्तव्यं। तथा च किम् आगतम्? द्वयोः सामग्र्योः प्रतिबन्धक भावद्वयं पुनश्च तत्र कार्यकारण भावद्वयम् इति रीत्या अभेद संसर्गतावादि मते गौरवमापन्नं भवति। तदेव उच्यते न च यत्र अभेदे विशेषण विभक्ते शक्तिभ्रमः स्वारसिक लक्षणाग्रहो वा तत्र सर्वमत एव अभेद प्रकारक बोधस्य नीलो घट इत्यादि वाक्यादुत्पत्त्या तादृश समविव्याहार ज्ञानस्य द्विविध बोधे हेतुताद्वयं कल्पनीयम् अभेदस्य संसर्गवादिनेति गौरवम्। एवं तादृश संविव्याहार ज्ञान घटित सामग्र्याः भिन्न योग्यता ज्ञान घटितत्वेन पुनश्च तदेवाः भिन्न योग्यता ज्ञान घटितत्वेन द्वैविध्यमिति भिन्न प्रत्यक्ष भिन्न विषयक प्रत्यक्षादिकं प्रति तादृश शाब्द सामग्री प्रतिबंधकताया अपि आधिक्यमिति वाच्यम्। तत्र गदाधरः ब्रवीति समादधाति अभेदस्य संसर्गवादिना उक्तस्थलेपि तत्संसर्गक बोधस्यैव उपगमात् इति दिक्। अर्थात अभेदस्य संसर्ग मर्यादया भानं यः स्वीकरोति सः भ्रमस्थलेपि अभेद संसर्गकमेव बोधं स्वीकरोति। अभेद प्रकारकं बोधं सः न स्वीकरोति। यद्यपि तत्र एषा समस्या आपद्यते यत् अभेदस्य भवान् पदा शक्ति भ्रमाद उपस्थितिः तत्र स्वीकरोति,
अभेदस्य यदि शक्तिभ्रमात् उपस्थितिर्भवति तर्हि उपस्थितस्यार्थस्य संसर्गमर्यादया भानं कथं भवेत्? तर्हि तत्र एवं प्रोच्यते यत् वस्तुतः एवं प्रतिपाद्यते यत् भ्रमः वस्तुतः संसर्गतावादिनः समाधानम् इदं भवति यत् तादृशः शक्तिभ्रमस्तु न भवितुमर्हति। अथ च स्वारस्यिकलक्षणाग्रहस्य तथा शाब्दबोधं प्रति कारणत्वं नैव अङ्गीकर्तव्यम्। कथं शक्तिभ्रमः न भवितुमर्हति? शक्तिभ्रमः न भवितुमर्हति अत्र कारणमिदं यत् यदि विभक्तेः अभेदे कुत्रचित् शक्ति स्वीकृता स्यात् तर्हि तत्र विभक्तेः अभेदे शक्तिभ्रमः भवितुमर्हति, परन्तु तथा तु नास्ति, तथा नास्ति। अतएव तादृशः भ्रमस्तु न भवितुमर्हति। पुनश्च स्वारस्यिकलक्षणाग्रहात् कदाचित् उपस्थितिं यदि भवान् वदति चेत् तर्हि तत्रापि तस्यां परिस्थितावपि अभेद संसर्गकः बोध एव भवति इति सः वदति। सति चैवं न द्विविध कार्यकारण भावः कल्पनीयः, न वा द्विविध प्रतिबद्ध प्रतिबंधक भावः कल्पनीयः, सर्वमपि समंजसं भवति। तदेवाह। गुरुजी, हाँ। पदार्थः यदि कस्यचित् पदस्य अर्थः संसर्गरूपः अस्ति तर्हि तस्य यदि संसर्गमर्यादया भानं स्वीकुर्मः तर्हि कः क्लेशः? तत्र एवं पूर्वं प्रतिपादितमस्ति यत् एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते, तर्हि सोऽयं यः पदार्थः सः पदार्थः संजातः, तर्हि पदार्थस्य संसर्गमर्यादया भानं कथं भविष्यति? एवं पश्यतु, तस्यैव संसर्गमर्यादया भानं स्वीकर्तव्यं यस्य पदादुपस्थितिर्न भवति। यस्य तु पदादुपस्थितिः तस्य प्रकारतया वा विशेष्यतया वा भानम् अङ्गीकर्तव्यम्। यथा तत्र राज्ञः पुरुषः इत्यादिकम् अस्ति, तत्र वैयाकरणमते षष्ठी विभक्तेः स्वस्वामी भावः सम्बन्धः अर्थः। तर्हि स्वस्वामी भाव सम्बन्धेन राजपदार्थः पुरुषे विशेषणं भवति। तर्हि सम्बन्धस्य सम्बन्धरूपेण एव प्रतीतिः अभवत्। सः स्वस्वामी भावः विशेषणरूपेण वा प्रकाररूपेण वा तत्र एषैव समस्या, तत्र एषैव समस्या विद्यते यत् विभक्तीनां कश्चन अर्थः स्वीकर्तव्यः न वा? विभक्तीनां सर्वासामेव विभक्तीनां कश्चन अर्थः स्वीक्रियते न वा? यदि विभक्तीनां सार्थकत्वं स्वीक्रियते तदानीं तु विभक्त्यर्थस्य प्रकारतैव भानम् अङ्गीकर्तव्यम्। यदि तावत् सार्थकत्वमपि द्विविधं भवति, एकं वाचकत्वरूपं सार्थकत्वम्, अपरं द्योतकत्वरूपं सार्थकत्वम्। यदि तावत् विभक्तीनां वाचकत्वरूपं सार्थकत्वं स्वीक्रियते तर्हि विभक्त्यर्थस्य संसर्गमर्यादया भानं कदाचिदपि न भवति। तत्र विभक्त्यर्थस्य प्रकारतयैव भानं भविष्यति तस्य पदार्थत्वात्। यदि तु विभक्तेः द्योतकत्वं स्वीक्रियते, द्योतकत्वरूपं सार्थकत्वं स्वीक्रियते, तर्हि तस्य संसर्गमर्यादया भानं भवितुमर्हति। तर्हि यदि द्योतकत्वरूपं सार्थकत्वं स्वीक्रियते विभक्तीनां तदानीं तु संसर्गमर्यादया भानं भवितुमर्हति, परन्तु तदानीम् इमं वक्तव्यं यत्
योऽयं स्वस्वामी भावः सम्बन्धः अस्ति सः स्वस्वामी भाव सम्बन्धः राजपदोत्तर षष्ठी विभक्त्या वाच्यो न भवति, अपितु षष्ठी विभक्त्या द्योत्यो भवति। द्योत्यो योऽयम् अर्थः सः अर्थस्तु संसर्ग मर्यादया भातुमर्हति। योऽयम् अर्थः वाच्यः तस्य तु संसर्ग मर्यादया भातुमर्हति। तदेव अवगतम्? इदानीं तावत् स्तोकं पचति मृदु पचति इत्यादौ तत्र पूर्वं प्रतिपादितं यत् अभेदान्वयबोधश्च स्वसमानविभक्तिकेन स्वाव्यवहितपूर्ववर्तिना च पदोपदेन उपस्थापितस्यैव बोध संसर्गमर्यादया भासते। इदानीम् एकम् अपरम् उदाहरणं समुपस्थापयति यत्र तावत् तादृशी स्थितिर्नास्ति, समानविभक्तिकपदोपस्थाप्यत्वं नास्ति, अथ च स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्यत्वं नास्ति। तथा स्तोकं पचति मृदु पचति। स्तोकं पचति इत्यत्र स्तोकाभिन्नपाकस्य बोधः भवति, परन्तु स्तोक पदार्थः यः अस्ति सः पचति पद समानवचनक समानविभक्तिक पदोपस्थाप्यः नास्ति। कथं समानविभक्तिकत्वं भवेत्? पचति इत्यत्र ति विभक्तिर्विद्यते, तिङ् विभक्तिर्विद्यते। स्तोकम् इत्यत्र सुप् विभक्तिर्विद्यते। कथं तावत् समानविभक्तिकत्वं स्यात्? पुनश्च स्वाव्यवहित पूर्ववर्ती पदोपस्थाप्यत्वमपि नास्ति, तर्हि अभेदान्वयबोधः कथं भवेत्? तदेव प्रोक्तम्। स्तोकं पचति मृदु पचति इत्यादौ विरुद्ध विभक्त्यवरुद्ध पदोपस्थापितः स्यात्। स्तोक मृद्वादेर्धात्वर्थपाकादौ अन्वयोऽपि व्युत्पत्ति सिद्धः, परन्तु अयम् अन्वयः व्युत्पत्ति सिद्धः अस्ति, अनुभव सिद्धः अस्ति। तदनुरोधेन च द्वितीयान्तपद धातुपदयोः संविव्याहारस्य अभेदान्वयबोधोपैक आकाङ्क्षत्वम् उपगम्यते। तथा च किं भवति? अनया रीत्या एतादृश व्युत्पत्ति बलात् एषः नियमः, एषा आकाङ्क्षापि कारणं स्वीकर्तव्या। तथा च द्वितीयान्तपद धातुपदयोः संविव्याहारः अभेदान्वयबोधोपैकाकाङ्क्षा इति स्वीकर्तव्यम्। द्वितीयान्तपद धातुपदयोः यः संविव्याहारः तस्य संविव्याहारस्य अभेदान्वयबोधोपैक आकाङ्क्षत्वं स्वीकर्तव्यम्। तदेवाह तदनुरोधेन च द्वितीयान्तपद धातुपदयोः संविव्याहारस्यापि अभेदान्वयबोधोपैक आकाङ्क्षत्वम् उपगम्यते। क्रियाविशेषणस्थले च न द्वितीयातिरिक्त विभक्तिरुत्पद्यते। क्रियाविशेषणस्थले यत्र क्रियायाः विशेषणत्वं, तत्र क्रियायां यद् विशेषणं भवति तद्वाचकं यत् पदं तत्र द्वितीयैव विभक्तिर्भवति। अतएव उच्यते अभेदान्वयबोधं प्रति द्वितीयान्तपद संविव्याहृत धातुपद रूपा आकाङ्क्षा कारणम्। अतएव स्तोकं पचति इत्यत्र द्वितीयान्तस्तोकपद संविव्याहृत पच धातु रूपं पदं विद्यते। अतएव एतादृशी आकाङ्क्षा तत्र विद्यमाना। अस्मात् कारणात् तत्रापि अभेदान्वयबोधो जायते, तत्र काचित् समस्या नास्ति। क्रियाविशेषणस्थले तदेव व्याख्याति। द्वितीयान्तत्वमेव कथम् आवश्यकं, किमर्थम् आवश्यकं? तत्र वदति क्रियाविशेषणानां द्वितीयान्तत्वमेव भवति। क्रियाविशेषणानां कर्मत्वं भवति, यतोहि एकम् अनुशासनमस्ति क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च। क्रियाविशेषणानां कर्मत्वं
क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च भवति। तर्हि क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च इति अनुशासनबलात् तत्र सर्वतापि नपुंसकत्वमेव भविष्यति। तथा च अनया रीत्या द्वितीयान्तपद संभिव्याहृत धातुपद रूपा आकांक्षा अभेदान्वय बोध प्रयोजिका भवति, काचित् समस्या नास्ति। अर्थात पूर्वम अभेदान्वय बोधं प्रति यस्य कारणता स्वीकृता तद भिन्ना एका इयं स्वतंत्रा कारणता स्वीकर्तव्या। तदेव क्रियाविशेषण तदेव पुनः पठामि। स्तोकं पचति मृदु पचति इत्यादो विरुद्ध विभक्त्य विरुद्ध पदोपस्थापितस्यापि स्तोक मृद्वादेर धात्वर्थपाकादावभेदान्वय बोधोपि व्युत्पत्ति सिद्धा तदनुरोधेन च द्वितीयान्त पद धातुपदयोः संभिव्याहारस्यापि अभेदान्वय बोधोपैक आकांक्षत्वम् उपगम्यते। क्रियाविशेषण स्थले च न द्वितीयातिरिक्त विभक्तिरुत्पद्यते। कुतः? क्रियाविशेषणानां कर्मत्वम् इत्यनुशासनेन तत्र कर्मत्वादिदेशात्। इदानीं तावत् एकाम् अपरां समस्यां समुपस्थापयति यत् भवान् वदति क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च, परन्तु स्तोकः पाकः इत्यपि प्रयोगः संजायते। तर्हि स्तोकः पाकः प्रयोगः इति संजायते, सोऽयं प्रयोगः कथं साधु भवेत्? यतो हि क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च इति रीत्या स्तोकं पाकः इत्येव साधु स्यात्, न तु स्तोकः पाकः। यतो हि अत्र पाक पदे पच धातुत्तरं का विभक्तिः? घञ् विभक्तिरस्ति। पच धातुत्तरं कः प्रत्ययः? घञ् प्रत्ययः विद्यते। भावे घञ्। भावे घञ् नाम तत्र तस्य प्रत्ययस्य कश्चन अर्थः न भवति। तर्हि पाकपदाद् यस्य अर्थस्य उपस्थितिर्भवति सोऽयम् अर्थः पच धातोरर्थः एव। तर्हि पच धातो अर्थः एव। तर्हि क्रियाविशेषणत्वमेव आगतं स्तोकपदार्थस्य। क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च इति रीत्या स्तोकः पाकः इति कदाचिदपि साधु न भवेत्। स्तोकं पाकः इत्येव साधु स्यात्। तदेव उक्तं न चैवं स्तोकः पाकः इत्यादावपि द्वितीया प्रसंगः तत्रापि स्तोकादेः क्रियायामेव विशेषणत्वात्। यतो हि तत्रापि स्तोकपदार्थस्य क्रियायामेव विशेषणत्वम् अस्ति। तदेव व्याख्याति। भावकृतां प्रयोग साधुत्वमात्रार्थकतया भावकृतां कश्चन अर्थः न भवति। भावे घञ् इत्यस्य अर्थः कः? अर्थात घञ् पदार्थस्य कश्चनापि अर्थः नास्ति। धातोर्यः अर्थः स एव बोधितः भवति। तर्हि भावकृतां प्रयोग साधुत्वमात्रार्थकतया धातुना एव तत्र पाकादि प्रतिपादनाद् इति वाच्यं, न च वाच्यं। तत्र उच्यते भोः क्रियाविशेषणानां कर्मत्वं नपुंसकत्वं च इत्यनुशासने क्रियापदस्य कश्चन विशिष्टः अर्थः विद्यते। कोऽयं विशिष्टः अर्थः? वदति क्रियापदस्य तत्र अर्थः भवति यत् सार्थक प्रत्ययान्त धातुपस्थाप्यः अर्थः। अर्थात सार्थक प्रत्ययान्त धातुपस्थाप्यः यः अर्थः सः भवति सार्थक प्रत्ययान्त धातुपस्थाप्यः। तर्हि सार्थक प्रत्ययान्त धातुपस्थाप्यः यः अर्थः भवति सः अर्थः यः तेन अर्थेन यः उपस्थितः अस्ति तत्र यद्विशेषणं तस्य विशेषणस्य कर्मत्वं भवति नपुंसकत्वं। यथा पचति इत्यत्र ति इति यत् पदमस्ति तस्य ति पदस्यापि कश्चन अर्थः अस्ति। तर्हि सार्थकोऽयं प्रत्ययः।
सार्थक प्रत्यांत धातु पच धातु पच धात्वर्थे स्तोक पदार्थस्य विशेषणत्वात् स्तोकं पचति इति प्रयोगः भवति। स्तोकः पचति इत्यत्र स्तोकः पाकः इत्यत्र तु सार्थक प्रत्यांत पच धातुर्नास्ति। सार्थक प्रत्यांत पच धातुर्नास्ति, अतएव सार्थक प्रत्यांत धातु उपस्थाप्यार्थत्वं तस्य नास्ति, अतएव तत्र स्तोकः पाकः इति प्रयोगः साधु भवति। तदेव स्तोकं स्थीयते तत्र उच्यते भो भवान् वदति अनया रीत्या स्तोकं पचति इत्यत्र पचति इत्यत्र ती पदं यदस्ति तस्य कश्चन अर्थः अस्ति। कश्चन अर्थः अस्ति अस्माद्धेतोः सार्थक प्रत्ययान्त पच धातुः अस्ति। तर्हि सार्थक प्रत्ययान्त पच धातु उपस्थाप्यतया तत्र सार्थक प्रत्ययान्त पच धातु उपस्थाप्ये अर्थे यस्य विशेषणत्वं तस्य नपुंसकत्वं भवति। परन्तु भवता उच्यते यत् घञ् प्रत्यये भावे घञ् भवति, तर्हि तत्र घञ् प्रत्यय स्थले सार्थक प्रत्ययान्त धातुः नास्ति, अतएव तत्र कर्मत्वं नपुंसकत्वं च न भवति। परन्तु वदतु भावाख्यातस्थले नाम स्तोकं स्थीयते, तर्हि स्तोकं स्थीयते इत्यत्र भाववाच्ये अयं प्रयोगः। भाववाच्ये अयं प्रयोगः भवति, तत्र आख्यातस्य क्रियाद्यर्थः न बोधितः भवति, कृतिः तत्र बोधिता न भवति, केवलं तत्र धातुपस्थाप्यः यः अर्थः स एव बोधितः भवति। तर्हि स्तोकं स्थीयते इत्यत्रापि आख्यातस्य निरर्थकत्वं, यथा स्तोकः पाकः इत्यत्र कृत् प्रत्ययस्य निरर्थकत्वं तथैव अत्रापि भावाख्यातस्य निरर्थकत्वं। यथा स्तोकः पाकः इत्यस्य साधुता तथैव स्तोकः स्थीयते इत्यस्य साधुतापत्तिः। तत्र वदति भो तथा नास्ति। स्तोकं स्थीयते इत्यत्र आख्यातस्य त इत्यस्य कृत्यादिरूपः अर्थः नास्ति, परन्तु वर्तमानकालरूपः अर्थस्तु विद्यते। तर्हि वर्तमानत्वं तेनैव बोध्यते, अतएव तत्रापि सार्थकता एव विद्यते। अतएव स्तोकं स्थीयते स्तोकः पाकः इत्यनयोर्द्वयोर्वाक्ययोः समानता नास्ति, साम्यं नास्ति। अवगतम्? स्तोकं स्थीयते इत्यादौ पाकस्य आख्यातस्यापि वर्तमानत्वार्थकतया सार्थकत्वात् उच्यते भो कदाचित् स्तोकं स्थीयते इत्यत्र वर्तमानकालः अविवक्षितः भवितुमर्हति। तो यदि वर्तमानकालः अविवक्षितः तदा किं कर्तव्यं? वर्तमानकालस्य अविवक्षायां तत्र द्वितीया कथं स्यात्? तत्र द्वितीया न स्यात्। तदेव उच्यते न च वर्तमानत्वादि अविवक्षायां द्वितीयानुपपत्तिरिति वाच्यं। तत्र वदति ग्रन्थकारः समाधानं ददाति। वर्तमानत्वादि विवक्षास्थलैव अर्थबोध स्वरूपयोग्यता प्रयोजिकाकांक्षाशालित्वेनैव तदविवक्षास्थलेऽपि भावाख्यातस्य अर्थवत्वात् उच्यते भो वर्तमानत्व विवक्षास्थले अर्थबोधकत्वं विद्यते एव। अतएव वर्तमानत्वस्य यत्र विवक्षा नास्ति तत्रापि अर्थबोध स्वरूपयोग्यता प्रयोजिका आकांक्षा तु तत्र विद्यते। अतएव अर्थबोध स्वरूपयोग्यता प्रयोजिकाकांक्षाशालित्वेन तद अविवक्षास्थलेपि अर्थात् तत्र यदुक्तमस्ति पूर्वं सार्थकत्व प्रत्यांत। सार्थकत्वं नाम अर्थप्रतीति जनकत्वं। सार्थकत्वं नाम अर्थप्रतीति जनकत्वं।
तर्हि अर्थप्रतीति जनकत्वं द्विविधं भवितुमर्हति। एकं फलोपधायकत्वरूपं जनकत्वम्, अपरं स्वरूपयोग्यत्वरूपं जनकत्वम्। तर्हि स्वरूपयोग्यत्वरूपं जनकत्वम् अत्र ग्राह्यं, फलोपधायकत्वरूपं जनकत्वं न ग्राह्यम्। तदेव उच्यते अर्थबोध। तर्हि स्वरूपयोग्यत्वरूपं जनकत्वं तु तत्र विद्यते एव, सार्थकत्वमनया रीत्या भविष्यति इति अभिप्रायः। अर्थबोधस्वरूपयोग्यता प्रयोजिकाकाङ्क्षाशालित्वेन तद अविवक्षास्थलेऽपि भावाख्यातस्य अर्थवत्वात्। केचित्तु तत्र केचन अन्ये सन्ति ये भिन्नां पद्धतिम् आश्रयन्ते। ते एवं वदन्ति, पाकः इत्यत्र के पच धातुना एव पाकरूपः अर्थः बोधितः भवति इति न, अपि तु घयन्तस्य पाकस्यापि पाके शक्ति, घयन्तस्य पाकपदस्य पाके स्वतन्त्रा शक्तिरस्ति। अतएव तेषां मते केचित्तु धातोरपि रिव घयन्तस्यापि पाकादौ शक्तिरूपेयते, अन्यथा सुविभक्त्यर्थ संख्या कर्मत्वादीनां तत्र पाकादौ अन्वयानुपपत्ते। तत्र कारणमिदं स्तोकं यदा यथा एवं प्रोक्तम् अस्ति, स्तोकम् ओदनस्य पाकः, ओदनस्य पाकः स्तोकं स्वल्पः अस्ति। तर्हि स्तोकं पश्यति, यदा स्तोकस्य, तत्र स्तोकं पश्यति इत्यत्र तु स्तोकम् ओदनस्य पाकं पश्यति, यदा उक्तं स्तोकम् ओदनस्य पाकं पश्यति, तर्हि स्तोकम् ओदनस्य पाकं पाकस्य ओदनस्य स्तोकं पाकं पश्यति, तर्हि स्तोकमपि पश्यति। तत्र वस्तुतः अयम् अभिप्रायः यत् पाकं पश्यति यदा प्रोक्तमस्ति, तर्हि पाकपदोत्तरं या द्वितीया, तस्याः द्वितीयायाः अर्थः कर्मत्वं। तत् कर्मत्वं कुत्र अन्वेति, कुत्र अन्वीयात्? तत्र नियमः अस्ति, विभक्त्यर्थस्य स्वप्रकृत्यर्थे एव अन्वयः, विभक्त्यर्थस्य स्वप्रकृत्यर्थे एव अन्वयः। तर्हि विभक्त्यर्थः, विभक्तिः यः अस्ति द्वितीया, तस्याः द्वितीयायाः प्रकृतिः कः? प्रकृतिः अस्ति पाकपदम्। तस्य पाकपदस्य कश्चन अर्थः नास्ति, तस्य पाकपदस्य कश्चन अर्थः नास्त्येव। तर्हि तस्य पाकपदस्य यदि कश्चन अर्थः नास्ति, तर्हि कस्मिन् अर्थे पाकपदोत्तरं या द्वितीया, तस्याः द्वितीयायाः अर्थः कर्मत्वं कुत्र अन्वीयात्? अवगतं? तर्हि तत्र समस्या आगता भवति। पुनश्च संख्यापि अर्थः भवति, सा संख्या कुत्र अन्वीयात्? प्रकृत्यर्थान्वित स्वार्थ बोधकत्वं प्रत्ययानाम् इति व्युत्पत्तिः। व्युत्पत्तिरेषा अस्ति यत् प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थ बोधकत्वं। प्रत्ययाः ये भवन्ति ते प्रकृत्यर्थेन अन्वितस्य स्वार्थस्य बोधकाः भवन्ति। तथा च धातूनां सुविभक्ति अप्रकृतित्वात्, धातूनां तु सुविभक्ति प्रकृतित्वं नास्त्येव। तर्हि किं कर्तव्यं भवति भवता, किं स्वीकर्तव्यं भवति? प्रकृत्येकदेशार्थे, प्रकृत्येकदेशार्थे प्रत्ययार्थान्वयः स्वीकर्तव्यः भवति। तत्तु व्युत्पत्तिविरुद्धम्। यतोहि नियमः अयमस्ति यत् पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन। परन्तु यदि पाकपदोत्तरं या विभक्तिः, तस्याः विभक्तेः यः अर्थः, सः अर्थः पाक पदार्थः यः नास्ति तस्मिन् अन्वीयते,
तर्हि तत्र तु महद् असामञ्जस्यं भवेत्। तदेव प्रकृत्येकदेशार्थेऽपि तर्हि भवद्भिः केवलं तस्यां परिस्थितौ एतदेव कर्तुं शक्यते यत् प्रकृत्येकदेशार्थेऽपि प्रत्ययार्थान्वयः स्वीक्रियते। तदानीमेव पच धात्वर्थे द्वितीयार्थस्य पच पाकपदोत्तर विभक्त्यर्थस्य अन्वयः कर्तुं शक्यः। तथा च पचन्तं पश्यति इत्यादितः पचमानं पश्यति इत्यादितश्च पाकादौ द्वितीयाद्यर्थकर्मत्वादि अन्वय प्रसंगात्। तर्हि पश्यतु, पाकं पश्यति इत्यत्र कस्य दर्शनं बोधितं भवति? पाकक्रियायाः दर्शनं बोधितं भवति। पचन्तं पश्यति इत्यत्र पाकक्रियाकर्तुः दर्शनं बोधितं भवति। परन्तु भवदुक्तरीत्या यदि पाकं पश्यति इत्यत्र पचधात्वर्थे पाके द्वितीयार्थकर्मत्वस्य अन्वयः, तर्हि समानैव रीतिः पचन्तं पश्यति पचमानं पश्यति इत्यत्रापि तत्रापि पाककर्मक दर्शन बोधनाय पचन्तं पश्यति इति प्रयोगापत्तिः, पचमानं पश्यति इति प्रयोगापत्तिः। तदेव उक्तम्। पचन्तं पश्यति इत्यादितः पचमानं पश्यति इत्यादितश्च पाकादौ द्वितीयाद्यर्थकर्मत्वादि अन्वयबोध प्रसंगात्। एकत्र विशेषणतया उपस्थितस्य अन्यत्र विशेषणत्वेन अन्वयस्य अभ्युत्पन्नतया तत्र प्रत्ययार्थ विशेषण पाकादेर्न कर्मत्वे विशेषणतया अन्वय इति चेत् भवान् वदति भो तत्र एकः अन्योपि नियमः अस्ति, सः नियमोऽपि बुद्धौ धर्तव्यः। एकत्र विशेषणत्वेन उपस्थितस्य अन्यत्र विशेषणतया अन्वयबोधः अन्वय व्युत्पत्ति विरुद्धः। तर्हि तत्र पचन्तं पश्यति इत्यत्र पचधातोः अर्थः पाकः, स पाकः क्रिया कृति विशेषणतया क्षत्रि प्रत्ययार्थ कृति विशेषणतया उपस्थितः। अतएव पाक पदार्थः अन्यत्र विशेषणतया अन्वेतुं नार्हति। अतएव पचन्तं पश्यति इति वाक्यात् पाककर्मक दर्शनस्य बोधो न भवति। पाकं पश्यति इत्यत्र तु पचधात्वर्थ कर्मक दर्शनस्य बोधः भवति, भवितुमर्हति। अवगतं? तदेव उच्यते। इति चेत् तथापि पाकादि विशेषणतया सुबर्थ संख्यायाः अन्वय संभवात्। उच्यते भो अस्तु, अनया रीत्या पाकस्य अन्वयः न भवितुमर्हति इति तु स्वीकृतम्। यतोहि पाकः पचधात्वर्थः पाकः कृति विशेषणतया उपस्थितः, सः अन्यत्र विशेषणतया अन्वेतुं नार्हति। परन्तु सुबर्थ एकत्वस्य पाक विशेषणत्वेन अन्वयः तु भवितुमर्हत्येव। पाकः विशेषणं भवेत्, विशेषणी भवतु नाम अन्यत्र कृतौ, परन्तु पाके कुतः सुबर्थस्य एकत्वस्य विशेषणतया अन्वयः न भवितुमर्हति? स तु भवितुमर्हति अन्वय संभवात्। तथापि पाकादि विशेषणतया सुबर्थ संख्यायाः अन्वय संभवात्। पुनश्च एकम् अपरमपि स्थलं प्रतिपादयति, यत्र पाककर्त्रादेर्दित्वादिकं बाधितम् पाकादेश्च अबाधितम्। यत्र पाककर्त्रादे दित्वादिकं बाधितम् एक एव जनः पश्यति पचति, तदानीं केनचित् उक्तं सः शाकमपि पचति तण्डुलमपि पचति। तर्हि पाकस्तु द्विविधः, द्वौ पाकौ स्तः, परन्तु पाचकः एक एव। तर्हि कः प्रयोगः तत्र भवति? पचमानं पश्यति इति प्रयोगः भवति, किं वा पाकं पश्यति इति पचमानः पश्यति इति पचमानं पश्यति इति प्रयोगः भवति, किं वा पचमानौ पश्यति इति प्रयोगः भवति, किं वा पचन्तौ पश्यति इति प्रयोगः भवति। तत्र तु पचन्तं पश्यति पचमानं पश्यति इत्येव प्रयोगः भवति। अयमेव प्रयोगः साधु।
परंतु भवदुक्तरीत्या अन्वयस्य शक्यत्वात् पचन्तौ पश्यति पचमानौ पश्यति इति प्रयोगस्यापि साधुता। यतो हि पाक पच धात्वर्थे विशेषणतया दिक्तस्य अन्वयः संभवति। तत्र पाकौ द्वौ स्तः, अतएव तस्तथा धातूपस्थाप्यर्थे तत्र दुर्वारत्वात् तदुक्तम्। तत्र पचन्तौ पश्यति पचमानौ पश्यति इत्यादि प्रयोग प्रसंगस्य दुर्वारत्वात्। तर्हि अत्रैव विरम्यते वा? सायंकाले 8 उपस्थिताः भवन्तु। अस्तु, वयम् 8 भविष्यामः। प्रणामः। किमपि वक्तव्यं? न 8 भविष्यामः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय